हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवहा तामावह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यां विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्याम् अस्तिनादप्रबोधिनीं श्रियं देवीमुपाह्वये श्रीमहादेवी जुषताम् कास्मौस्मितां हिरण्यप्राकारा मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपाह्वै श्रियं चन्द्रां प्रभासाम् यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिणीं शरणमहं प्रपद्ये लक्ष्मीर्मे नक्षतां त्वामुने आदित्यवर्णे तपसोदिजातो वनस्पतिस्तवृक्षोदबिल्वहं तस्य फलानि तपसानुदन्तु मायान्तराया च बाह्य अलक्ष्मीः उपैतु मां देवसः कीर्तिं च मणिना सह प्रादुभ्योऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृदिं ददातु मे शुक्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुदमे गृहात् गन्धद्वारां दुरादशां नित्यपुष्टां करिषिणीम् ईश्वरिगिं सर्वभूतानां तामिहोपाह्वये श्रियं। मनसः कामामकूतिं वाचः सत्यमा श्रीमहि पशूनां रूपमन्यस्य मयि श्रियः श्रयतां न्यशः कद्दमेनापजाबूदा मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सुजन्तु सिद्धानि चिक्लितवस मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्दां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीम् लक्ष्मीं जातवेदो मा आवहा आर्दां यः करिणीं यष्टिं सुवर्णां हेममालिनीं मा सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तामावह मा वः तामा जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यं प्रपूतम् गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुषि प्रयतो भूत्व जुहुयादाज्यमन्वहम् श्रियः पञ्चदशरम् च जपेत् आनन्दः कद्धमा चैव इति विश्रुतः ऋषयस्ते त्रयः पुत्रः स्वयं श्रीदेवदेवताम् पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे भजस्वं पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषतं देवी सर्वकामार्दसिद्धये पुत्रपौत्रं धनं धान्यम् अस्राजविगोरधम् प्रजानं भवसि माता आयुष्मन्त करोतु मां चन्द्राबं लक्ष्मीमीशानां सूर्याबं श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाबां श्रीमहालक्ष्मीमुपास्महे धनमग्निधनम् वायुधनम् सूर्योधनम् वसुः धनमिन्द्रो बृहस्वतिवरुणम् धनमश्नुते वैनतेयम् सोमम् पिब सोमम् पिबतु हृतः सोमम् धन्यस्य सोमिनो मह्यम् ददातु सोमिनि न क्रोधो न समात्सर्यम् न लोभो नाशुभा भवन्ति कृतपुण्यानां भक्तानाम् श्रीसूक्तं जपे सदा वर्षन्तु ते विभावरी अभ्यस्य विद्युतः रोहन्तु सर्वबीजन्यव ब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोऽनुकूले तत्पादपद्ममयी सन्निसत्वा यास पद्मासनास्त विपुलकटीतटि पद्मपत्रायताक्षी गम्भीरवर्तनाम्बिः स्तनबरनमितशुभ शुभ्रवस्तोत्तरीयाम् लक्ष्मी दिव्यै गजेन्द्रै मनिगणकचितै स्नापिता हेमकुम्भहे नित्यं सा पद्म स मम वसतु गृहे सर्वमाङ्गल्ययुक्ताम् लक्ष्मीं क्षीरसमुद्रराजातनयाम् श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेवावनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम् त्रैलोक्यकुटिम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वतीम् श्रीलक्ष्मी वरलक्ष्मीञ्च प्रसन्न मम सर्वदा वराङ्कुशौ पाशामभीतिमुद्राम् करैव हन्तिं कमलास्तनास्तम् बालार्कोटिप्रतिभांतिनेत्रम् मम्बं जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसादिके शरण्ये त्रयम्बके देवी नारायणी नमोऽस्तु ते ॐ महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्